रेकार्डिंग् आरब्धं। प्रार्थनाश्लोकं वदामः। पठामि संस्कृतं नित्यं वदामि संस्कृतं सदा ध्यायामि संस्कृतं सम्यक् वन्दे संस्कृतमातरम् संस्कृतस्य प्रसाराय नैजं सर्वं ददाम्यहम् संस्कृतस्य सदा भक्तो वन्दे संस्कृतमातरम् संस्कृतस्य कृते जीवन् संस्कृतस्य कृते यजन् आत्मानमाहुतं मन्ये वन्दे संस्कृतमातरम् हिन्दुधर्मं समाजं च पवित्रां संस्कृतिं तथा संरक्ष्य ननुकुर्याम विश्वं शान्ति समन्वितम्। इदानीम् अस्माकं शानच् अन्तःप्रकरणं चलति। शानचन्तप्रकरणे गतसप्ताहे वयं कर्तरि शानच् इति विषयं दृष्टवन्तः। कर्तरि प्रयोगे तत्र कथं शानच् प्रत्ययस्य प्रयोगः भवति इति। इदानीम् अस्मिन् सप्ताहे वयं कर्मणि शानच् इति विषयं पश्यामः। कर्मणि प्रयोगे भवन्तः जानन्ति यदा आत्मनेपदधातूनां वयं जानीमः वर्धते वन्दते इत्यादि प्रयोगाः भवन्ति। वर्धते वन्दते भुङ्क्ते इत्यादि प्रयोगाः कर्तरि भवन्ति। तेषां कर्मणि प्रयोगः अपि भवति। यदा वर्धते वर्धते इत्यस्य कथं भवति? वर्ध्यमानः वर्ध्यमाना वर्ध्यमानम्, अथवा वन्दते इत्यस्य वन्द्यमाना वन्द्यमानः वन्द्यमानम् इत्यादि भुज्यमानः भुङ्क्ते भुङ्क्ते इत्यस्य भुज्यमानः इत्यादि प्रयोगाः भवन्ति। अर्थात् कर्तरि आत्मनेपदक्रियाणां कर्तरि प्रयोगः इव कर्मणि प्रयोगः भवति। परस्मैपदधातूनामपि कर्मणि प्रयोगः भवति। यदा गच्छति तस्य कर्मणि प्रयोगः गम्यते। पठति तस्य कर्मणि प्रयोगः पठ्यते इत्यादि प्रयोगाः भवन्ति। तर्हि तत्र सर्वत्र सर्वेभ्यः क्रियापदेभ्यः शानच् प्रत्ययः भवति। तत्र सर्वेभ्यः क्रियापदेभ्यः शानच् प्रत्ययः भवति। कारणं पठ्यते इति आत्मनेपदमस्ति, पठति इति परस्मैपदं, परस्मैपदक्रिया। पठति इत्यस्मात् शत्रुप्रत्ययः भवति। तस्य कर्मणि प्रयोगः पठ्यते। तर्हि पठ्यते इति क्रियापदात् शानच् प्रत्ययः भवति। एवं गच्छति गम्यते गम्यमानः इति प्रयोगः भवति इति प्रयोगः भवति। एवम् आत्मनेपदधातूनामपि कर्मणि प्रयोगः भवति। यदा आत्मनेपदधातूनां कर्मणि प्रयोगः कथं भवति तत् पूर्वं मया उक्तं। वर्धते वर्ध्यमानः इत्यादि प्रयोगाः भवन्ति। तर्हि वयं तस्मिन् विषये अद्य पश्यामः। आं स्क्रीन् शेर् करिष्यामि। भवतां पुस्तके अपि एषः विषयः अस्ति तत्र, तथापि वयम् इतः द्रष्टुं शक्नुमः। यदा शत्रुशानच्, तत्र शत्रुशानच् इत्यत्र अग्रे गच्छामः। शानच् प्रत्ययः पूर्वोक्तविषयः शानच् प्रत्ययस्य कर्मणि प्रकरणम् इति अस्माकम् अद्यतनविषयः। तत्र कर्मणि शानच् इति अस्ति। पश्यामः कर्तरि कथं प्रयोगः भवति, कर्मणि कथं प्रयोगः भवति इति। पश्यतु, कर्तरि क्रियाः लट् लट् लकारमेव वयम् इदानीं पर्यन्तं स्वीकृतवन्तः। लट् लकारे कर्तरि प्रयोगे वर्धते वन्दते भुङ्क्ते इत्यादि धातवः।
तस्य शानच् प्रत्ययः भवति। कथं भवति? एतत् गतसप्ताहे वयं पठितवन्तः। वर्धते इत्यस्य वर्धमानः, वन्दते इत्यस्य वन्दमानः, भुङ्क्ते इत्यस्य भुञ्जानः इत्यादि प्रयोगान् वयं गतसप्ताहे पठितवन्तः। तर्हि तस्य कर्मणि वयं पश्यामः। यदा वर्धते, वर्धते इति क्रियापदस्य कर्मणि प्रयोगः कथं भवति? वर्ध्यते इति भवति। यदा यक् प्रत्ययः भवति, तत्र वन्दते इत्यस्य वन्द्यते इति प्रयोगः भवति। अनन्तरम् अग्रिमं किं भवति? भुङ्क्ते इत्यस्य कथं प्रयोगः? भुज्यते, भुज्यते इति भुज्यते, भुज्यते इति प्रयोगः भवति। तर्हि एतस्य इदानीं वयं शानच् प्रत्यये पश्यामः कथं रूपाणि भवन्ति। पश्यतु कथं भवन्ति। वर्ध्यते इत्यस्य वर्ध्यमानः इति प्रयोगः भवति। पुल्लिङ्गे अस्ति, पुल्लिङ्गे दत्तः अस्ति, स्त्रीलिङ्गे तु अकारान्तशब्द एव वर्ध्यमाना, वर्ध्यमानम् इति प्रयोगः भवति। वन्द्यमानः, वन्द्यमाना, वन्द्यमानम् इति प्रयोगः भवति। भुज्यते इत्यस्य भुज्यमाना इत्यादि प्रयोगः भवति। अनन्तरम् अत्र तु सर्वत्र एकवैशिष्ट्यं नाम वयं पश्यामः न, तेतः पूर्वं कः स्वरः इति अस्माकम् एकः विषयः अस्ति। तेतः पूर्वं यदि अकारः भवति चेत् मुमागमः भवति, अकारः अकारेतरवर्णः भवति चेत् मुमागमः न भवति इति अस्ति। परन्तु कर्मणि प्रयोगे सर्वदा तेतः पूर्वम् अकारः भवत्येव। यदा अकारः तत्र सर्वत्र भवति, सर्वप्रयोगेषु अकारः भवति। तेतः पूर्वम् अकारः भवति। पश्यतु, वर्ध्यते तत्र तेतः पूर्वम् अकारः, वन्द्यते तेतः पूर्वम् अकारः, भुज्यते तेतः पूर्वम् अकारः। इदानीं कर्तरि परस्मैपदधातूनामपि एवमेवं भवति। यदा पठति पठ्यते, गच्छति गम्यते इत्यादि प्रयोगाः भवन्ति। तर्हि अत्र सर्वत्र तेतः पूर्वं कः वर्णः भवति? स्वरः भवति, अकारः भवति। तेतः पूर्वम् अकारः भवति इति कृत्वा मुमागमः सर्वत्र भवति। मुमागमः सर्वरूपेषु भवति। कर्मणि शानच् प्रत्यये मुमागमः तु निश्चयेन भवति, सर्वत्र भवति इत्यर्थः। तत्र भेदः नास्ति। तदनन्तरं पुनः तत्र तर्हि एवं प्रयोगः एतस्य वैशिष्ट्यं। तर्हि कर्मणि नित्यं मुमागमः इति, कर्मणि नित्यं मुगागमः इति अस्माभिः ज्ञातव्यं। कर्मणि प्रयोगे मानः इत्येव रूपं भवति, आनः इति रूपं न भवति। मानः इत्येव अन्ते भवति, आनः इति न भवति इत्यर्थः, न भवति इत्यर्थः। तदनन्तरं पुनः अग्रे गच्छामः। तत्र अग्रिमः विषयः वर्ध्यते इति अस्ति। वर्ध्यते, तदनन्तरं पश्यतु तस्य प्रक्रिया पश्यामः। तत्र वर्ध्यते इति अस्ति। वर्ध्यते इति अस्ति चेत् वर्ध्य इति एक ते, अनन्तरं तत्र विश्लेषणं कृतमस्ति। वर्ध्य अ ते इति भवति तत्र स्वरविन्यासः। तत्र वन्द्यते इत्यस्य कथं भवति? तत्र वन्द्य आ ते इति भवति। भुज्यते, भुज्य आ ते इति भवति। तर्हि तत्र पश्यतु, एतदेव अहं पूर्वम् उक्तवान्। स नियमः कर्मणि तेतः पूर्वं सर्वदा अकारः भवति एव। अतः कर्मणि शानचन्तरूपेषु मुगागमः भवति एव इति, अर्थात् निश्चितरूपेण तत्र मुगागमः भवति इति अयं नियमः। इदानीं वयं किञ्चित् अभ्यासान् कारयामः। पश्यतु, तत्र प्रथमम् अस्ति गम्यते। गम्यते इति अस्ति। एतत् गच्छति इति अस्ति। गच्छति इत्यस्य कर्मणि क्रिया, कर्मणि गम्यते, तस्य शानच् प्रत्ययः अस्ति गम्यमानः इति। अर्थात् गच्छति, गम्यते, गम्यमानः इति शानच् प्रयोगः। इदानीम् अग्रिमरूपाणि भवन्तः वदन्तु। तत्र पश्यामः वयं। वन्द्यते किं भवति? वन्द्यमानः, वन्द्यमानः इति भवति। नेक्स्ट्। प्राप्यते,
खाद्यते खाद्यमानः एवम् एवम् श्रूयते श्रूयते श्रूयमानः श्रूयमाणः लिख्यते लिख्यते लिख्यमानः क्रियते क्रियते क्रियमाणः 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 प्राप्यते प्राप्यमानः प्राप्यमानः इति भवति। तत्र प्रा उपसर्गः अस्ति इति कृत्वा अत्र नकारस्य नत्वं नास्ति। अग्रे रक्ष्यते रक्ष्यते रक्ष्यमाणः। भवन्तः मम स्क्रीन् द्रष्टुं शक्नुवन्ति खलु? किञ्चित् पृष्ठतः अस्ति इदानीं पृष्ठतः भवति। अहं न जानामि तद् इण्टर्नेट् वस्तुतः प्रकाशवेगः शब्दवेगात् अधिकः, परन्तु अत्र शब्दवेगः अधिकः। प्रकाशः मन्दम् आगच्छति, शब्दः तु प्रथमम् आयाति। अहं भवतां कथनात् अहं ज्ञातवान्, अतः मम अस्तु अहम् अड्वान्स् करिष्यामि। अस्तु इदानीम् आगतम्। आम् आम् उच्यते उह्यमानः तदनन्तरम् उच्यते उच्यमानः अग्रिममस्ति तत्र प्रयुज्यते इति अस्ति। प्रयुज्यमानः तर्हि एवं सर्व शानच् प्रत्ययः कर्मणि प्रयोगे भवति। इदानीं तस्य वयम् एवं कुर्मः, कर्तरि शानच्, तदनन्तरं कर्मणि रूपं, तदनन्तरं कर्मणि शानच् इति वयं पश्यामः। इत्युक्ते वर्तमानकाले कर्तरि क्रियापदं, तस्य कर्तरि शानच्, तदनन्तरं तस्य कर्मणि रूपं, तदनन्तरं तस्य कर्मणि शानच् इति कर्तरि कर्मणि इति उभयमपि एकदा पश्यामः। आत्मनेपदीनां क्रियापदानां कर्तरि शानच् रूपं तत् पश्यामः। कथं भवति? कर्मणि रूपं, कर्मणि शानच् रूपम् इति क्रियापदानाम् एवं क्रमः भवति। यदा उदाहरणं पश्यतु, वन्दते इति क्रियापदं, वन्दते इति क्रियापदम् आत्मनेपदधातुः अस्ति इति कृत्वा साक्षात् शानच् प्रत्ययः वन्दमानः। तस्य कर्मणि प्रयोगः वन्दते इत्यस्य वन्द्यते। तस्य शानच् प्रत्ययः वन्द्यमानः। इदानीं चत्वारि रूपाणि अपि आगतानि सन्ति अत्र। वन्दते वन्दमानः, वन्द्यते वन्द्यमानः इति रूपाणि भवन्ति। एवं वयम् अभ्यासं कुर्मः। अत्र वयम् आत्मनेपदधातूनामेव पश्यामः। प्रथमं पश्यतु, इदानीं तत्र धातवः दत्ताः सन्ति। प्रथमः धातुः अस्ति वर्धते इति प्रथमः धातुः। तर्हि तस्य कर्तरि शानच् रूपं किं भवति? वर्धमानः। इदानीं वर्धते इत्यस्य कर्मणि रूपं वदतु। सत्यम्। इदानीं तस्य शानच् वदतु। वर्ध्यमानः। स्पष्टमभवत्। इदानीम् एवम् अस्माभिः अग्रे करणीयमस्ति। कुरुते क्रियमाणः कुर्वाणः। ओ कुर्वन्ति कुर्वाणः। इदानीं कुरुते इत्यस्य कर्मणि रूपं वदतु। क्रियते इति रूपं भवति, क्रियते इति रूपं भवति। कुरुते क्रियते क्रियमाणः नकारः भवति। एवं क्रियमाणः इति रूपं भवति। सत्यं न? तर्हि अग्रिमं किमस्ति? प्रार्थयते प्रार्थयमानः
प्रार्थमाणः प्रार्थयमानः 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 प्रार्थ्यते प्रार्थ्यमानः मानः मानः इदानीं सम्यक् अभवत् इदानीं क्रीणीते क्रीणीते क्रीणानः सत्यं क्रीणानः तेतः पूर्वम् आ नास्ति ईकारः तेतः पूर्वम् आ नास्ति चेत् सत्यं क्रीणानः तत्र आ न भवति माना न भवति क्रीणीते क्रीणानः रैट् इदानीं क्रीणीते इत्यस्य कर्मणि रूपं वदतु क्रियते करेक्ट् क्रियते क्रियमाणः सरलमस्ति तत् सरलमस्ति दीर्घः कर्मणि शानच् सरलमस्ति क्रियमाणः कर्मणि शानच् पदं शीघ्रं भवति कारणं तेतः पूर्वं सर्वत्र तत्र मुगागमः भवति कर्तरि मध्ये एव किञ्चित् कर्तरी भवति प्रयुङ्क्ते युञ्जमानः प्रयुञ्जानः मानयि प्रयुङ्क्ते चेतः पूर्वं ककारः प्रयुञ्जानः भवन्तः गतसप्ताहवर्गस्य गृहाभ्यासं न कृतवन्तः इति मन्ये एतत् सर्वं गतसप्ताहे मया उक्तमासीत् प्रयुङ्क्ते प्रयुञ्जानः प्रयुज्यते प्रयुज्यते प्रयुज्यमानः परीक्षते परीक्षते परीक्षमाणः परीक्षयते परीक्षमाणः परीक्ष्यते परीक्ष्यमाणः अग्रे सहते सहमानः सह्यते सह्यते सहमानः सह्यते सह्यमानः याचते याचते याचमानः याच्यते याच्यमानः यच्यते याच्यते याच्यमानः याचते याच्यमानः याच्यते इति भवति तस्य कर्मणि प्रयोगः याच्यमानः इति भवति याच्यमानः इति भवति तत्र प्रयोगः भवति रैट् वयम् अग्रे गच्छामः इदानीम् अग्रिमम् अस्ति किञ्चित् ध्यानेन अग्रे गच्छामः वयम् इदानीम् अग्रिमरूपाणि पश्यामः अग्रे रूपाणि सन्ति प्रकाशते प्रकाशमानः प्रकाश प्रथमं किं द्रष्टव्यम् अस्माभिः रूपं दृष्ट्वा तेतः पूर्वं कः स्वरः तेतः पूर्वम् अकारः अस्ति मानः तेतः पूर्वम् अकारः नास्ति मानः अकारः आनः अनन्तरं प्रकाश्यते प्रकाश्यमानः शङ्कते शङ्कते शङ्कमानः शङ्क्यमानः सेवते सेवमानः सेव्यते सेव्यमानः सरलमस्ति वर्धते वर्धमानः वर्ध्यते वर्ध्यमानः चिनुते चिन्वानः चीयते कर्मणि प्रयोगे चीयते इति प्रयोगः चीयते नेक्स्ट उपयुङ्क्ते उपयुज्यमानः उपयुङ्क्ते उपयुज्यमानः प्रयुङ्क्ते किमस्ति प्रयुङ्क्ते
प्रयुज्यमानः उपयुज्यानः प्रयुज्यानः उपयुञ्जानः प्रयुक्ते प्रयुक्ते प्रयुञ्जानः उपयुञ्जानः अत्र मकारः उपयुज्यते उपयुञ्जानः उपयुज्यमानः उपयुज्यते उपयुज्यमानः वञ्चयते वञ्चयमानः वञ्च्यते वञ्च्यमानः वञ्च्यमानः। पश्यतु, एतत्तु इदानीं वयं यान् धातून् अत्र वयं दृष्टवन्तः, ते सर्वे धातवः आत्मनेपदी धातवः, तस्य कर्मणि रूपं वयं दृष्टवन्तः। एवं परस्मैपदधातूनाम् अपि कर्मणि प्रयोगे तथा भावे प्रयोगे प्रयोगत्रयम् इति वयं पूर्वं दृष्टवन्तः। कर्तरि प्रयोगः, कर्मणि प्रयोगः, भावे प्रयोगः इति। तर्हि तत्र कर्मणि प्रयोगे भावे प्रयोगे सर्वेपि धातवः तत्र किं भवति? कर्मणि प्रयोग आत्मनेपदिनः एव भवन्ति कर्मणि प्रयोगे। यदा रामः पाठं पठति इति वाक्यं, रामेण पाठः पठ्यते, रामेण पाठः पठ्यते इति कर्मणि प्रयोगः। तर्हि पठति इति क्रियापदम् अस्ति चेत्, पठति इति क्रियापदम् अस्ति चेत् किं भवति? तत्र पठन् इति शत्रुप्रत्ययः भवति। परन्तु पठ्यते इति यदा भवति तदा आत्मनेपदं भवति। आत्मनेपदं भवति चेत् तत्र शत्रु न भवति, शानच् भवति। तर्हि धातुः परस्मैपदी धातुः, परन्तु प्रयोगः कर्मणि प्रयोगः। यदा यत्र कर्मणि प्रयोगः भवति तत्रापि शानच् प्रत्ययः भवति इति कथनस्य आशयः। तदेव इदानीम् अस्माकम् अग्रिमः विषयः। तत्र पश्यामः वयं, कुत्रचित् शत्रु भवति, कुत्रचित् शानच् भवति। अर्थात् तत् पश्यामः, कर्तरि परस्मैपदी धातुः शत्रु प्रत्ययः भवति, आत्मनेपदी धातुः भवति चेत् शानच् प्रत्ययः भवति। एतद् भवन्तः जानन्ति, इदानीं वयम् एतत् पठितवन्तः। कर्तरि परस्मैपदधातुभ्यः शत्रुप्रत्ययः, आत्मनेपदी धातुः अस्ति चेत् तत्र शानच् प्रत्ययः भवति। तत्र वयं जानीमः। तदनन्तरं कर्मणि पश्यामः। कर्मणि कथं भवति? कर्मणि पश्यतु, नित्यम् आत्मनेपदं भवति। कर्मणि नित्यम् आत्मनेपदं भवति। तत्र आत्मनेपदं भवति इति कृत्वा तत्र किं भवति? भवन्तः द्रष्टुं शक्नुवन्ति? आं महोदय। इदानीमेव भावे प्रयोगे अपि तत्र नित्यम् आत्मनेपदं भवति। भावे प्रयोगे अपि नित्यम् आत्मनेपदं भवति इत्यर्थः। तत्र किं भवति? कः प्रत्ययः भवति? शानच् प्रत्ययः भवति। कारणं तत्र कर्मणि प्रयोगे वा भवतु, भावे प्रयोगः भवे वा भवतु, नित्यम् आत्मनेपदं भवति इति कृत्वा तत्र शानच् भवति। एतद् एकस्य सारांशः। कर्तरि परस्मैपदधातुः शत्रुप्रत्ययः, कर्तरि आत्मनेपदी धातुः शानच् प्रत्ययः, कर्मणि प्रयोगे भावे प्रयोगे च रूपं किमपि भवतु सर्वम् आत्मनेपदी एव भवति इति कृत्वा तत्र सर्वदा शानच् प्रत्ययः भवति। सर्वदा शानच् प्रत्ययः भवति। पश्यतु, तर्हि शानच् प्रत्ययस्य स्थानानि कानि? इदानीं पश्यतु, कर्तरि आत्मनेपदी धातुभ्यः शानच्, कर्मणि प्रयोगे शानच्, भावे प्रयोगे शानच् इति शानच् प्रत्ययस्य एवमेवं प्रयोगस्थानानि। पश्यतु पुनरेकवारं, कर्मणि नित्यमात्मनेपदं, भावे नित्यमात्मनेपदं, तत्र शानच् प्रत्ययः, तदनन्तरम् इदानीम् आहत्य एवं भवति। एवं शानच् प्रत्ययः भवति। तर्हि शत्रुप्रत्ययस्य स्कोप् कुत्र अस्ति? कर्तरि केवलं परस्मैपदधातुभ्यः शत्रुप्रत्ययः, अधिकभागः अर्थात् 1/4 शत्रुप्रत्ययः, अन्यत् 3/4 किं भवति? शानच् प्रत्ययः भवति इति तस्य आशयः। इदानीं तस्य कानिचन उदाहरणानि वयं पश्यामः, किञ्चित् अभ्यासं कुर्मः। इदानीं
अभ्यासार्थम् इदानीम् अस्माकं हस्ते अस्ति पठति इति। तर्हि कर्तरि कर्मणि अनन्तरं कर्मणि शानच् इति भवति। तत्र कर्मणि कर्तरि शानच् वा शत्रु वा, अहं शानच् इत्येव तत्र मुद्रितमस्ति। यदि आत्मनेपदधातुः अस्ति चेत् तत्र शानच् भवति कर्तरि। कर्मणि यदि परस्मैपदं धातुः अस्ति चेत् शत्रुप्रत्ययः भवति। तेन कारणेन तत् कैप्शन् मध्ये यदा मुद्रणकाले शत्रुन्दम् इति मुद्रणं विस्मृतवान्, तत्र क्षम्यतां, तत्र तथा अवगन्तव्यं। सम्यक्। पठति तर्हि शत्रु भवति, पठन् भवति, पठन् पठन् इदानीं तस्य कर्मणि रूपं वदतु। पठ्यते पठ्यमानः पठ्यमानः एवं एवं। लिखति लिखन् लिखन् लिख्यते लिख्यते लिख्यमानः लिख्यमानः नेक्स्ट शृणोति शृण्वन् श्रूयते श्रूयमानः गुड। अवलोकते अवलोकते अवलोकन् अवलोकते आत्मनेपदी अस्ति। शानच् अवलोकमानः अवलोकमानः क्षम्यतां, तत्र मुद्रणदोषः अस्ति, तद् क्षम्य। तत्र किं भवति? अवलोकमानः अवलोकमानः इति भवति, अवलोकमानः इति भवति। अवलोक्यते अवलोक्यमानः सत्यं सत्यं, तत्र किञ्चित् मुद्रणदोषः जातः। अवलोक्यते अवलोक्यमानः। अस्तु। नयन् नयति नयति नयन् नयन् नीयते नीयते नीयमानः रैट्। पिबति पिबति पिबन् पीयते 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 पीयमानः योग्यं। स्मरति स्मरति स्मरन् मर्यते स्मर्यते स्मर्यमानः स्मर्यते स्मर्यमानः स्मर्यमाणः नकार स्मर्यमाणः ईक्षते ईक्षते ईक्षमाणः ईक्ष्यते ईक्ष्यमाणः ऐक्ष्यते भवति ईक्षते ईक्ष्यते ईक्ष्यमाणः ईक्षमाणः गायति गायन् गायन् गीयते गीयते गीयमानः गीयमानः सूचयति सूचयति सूचयन् सूचयन् सूच्यते सूच्यमानः गृह्णाति गृह्णन् गृह्यते गृह्यते गृह्यमानः गृह्यते गृह्यमानः एवं भवति। इदानीं वाक्यप्रयोगं वयं पश्यामः। एवं इदानीं शब्दप्रयोगान् वयं दृष्टवन्तः। तत्र कथं वाक्यरचना भवति इति पश्यामः। तत्रापि एवमस्ति। यदि कर्मणि शानच् भवति इति चिन्तयतु। यदा कर्तरि शत्रुप्रत्ययः यदा भवति, सः शत्रुप्रत्ययः कर्तृपदस्य विशेषणं भवति। यदा उदाहरणं वयं तत्र स्मरामः, यदा यदा कर्तरिप्रयोगे, यदा उदाहरणं रामः पुस्तकं पठति इति चिन्तयतु। वाक्यं रामः पुस्तकं पठति, तर्हि पठति इत्यस्य पठन् इति क्रियापदं शत्रुप्रत्ययः भवति। पठन् इति कस्य विशेषणं भवति? रामः इत्यस्य विशेषणं भवति। रामः पठति, पठन् रामः इति भवति। इत्युक्ते कर्तृसम्बन्धः भवति। कर्मणि शानच् मध्ये कथं भवति? कर्मणि शानच् मध्ये सम्बन्धः कर्मणा सह सम्बन्धः भवति। यदा उदाहरणं, यदा रामः पुस्तकं पठति इत्युक्ते पठन् रामेण पुस्तकं रामः पुस्तकं पठन् अस्ति इति भवति। परन्तु रामेण पुस्तकं पठ्यते इत्यत्र
पुस्तकं पठ्यते इत्यनयोः सम्बन्धः तर्हि पठ्यमानं पुस्तकम् इति भवति पठ्यमानं पुस्तकम् इति भवति कर्मणि शानच् पश्यतु शत्रुप्रत्ययः वा शानच् प्रत्ययः क्रियाविशेषणं भवति तद् वस्तुतः किं भवति विशेषणमेव अस्ति विशेषणं भवति चेत् तस्य विशेष्यं तु आवश्यकमेव विशेषणं केवलं विशेषणं तु न तिष्ठति तर्हि विशेष्यं कर्तरि कर्ता विशेषणं विशेषं भवति कर्मणि कर्मविशेषं भवति तदेव कर्मणि शानच् कर्मणः विशेषणं भवति यदा कर्तरि शत्रु वा भवतु शानच् वा भवतु तद् कर्तुः विशेषणं भवति कर्मणि शानच् महोदय एकः प्रश्नः अस्ति तर्हि पठ्यमानं पुस्तकम् अस्ति तथा एव वाक्यं भवति रामस्य सम्बन्धः एव न चिन्ता मा करोतु वाक्यमहं वदामि वाक्यमहं दर्शयामि यथा केवलमहं मम उपोद्घातः एषः वाक्यं प्रति वयं प्रविशामः इदानीं पश्यामः तर्हि मम अहं सिद्धान्तम् उक्तवान् कथं कर्तरि शत्रुप्रत्ययः शानच् प्रत्ययः कर्तुः विशेषणं भवति कर्मणि शानच् प्रत्ययः कर्मणः विशेषणं भवति इति बेसिक् सिद्धान्तः एतत् सिद्धान्तः प्रयोगान् पश्यामः सिद्धान्तेन कार्यम् अधिकं न चलति सिद्धान्तं तु इतः श्रुत्वा इतः गच्छति प्रयोगेण लाभः भवति तर्हि वयं प्रयोगान् पश्यामः पश्यतु इदानीम् अहं कर्तरि प्रयोगं दर्शयामि अनन्तरं कर्मणि प्रयोगः पश्यतु रामः पुस्तकं पठति इति वाक्यं रामः पुस्तकं पठति तत्र कथं सम्बन्धः भवति कयोः सम्बन्धः भवति पठति रामः पठति एवं भवति तस्य पश्यतु कथं प्रयोगः भवति इदानीं वाक्ये पुस्तकं पठन् रामः इति भवति पश्यतु पुस्तकं रामः पुस्तकं पठति तर्हि सम्बन्धः अस्ति रामः पठति कथं कर्तृसम्बन्धः तन कारणेन पुस्तकं पठन् रामः इति प्रयोगः इदानीं वयं कर्मणि प्रयोगं पश्यामः कथमस्ति रामेण पुस्तकं पठ्यते तर्हि सम्बन्धः कयोर्मध्ये सम्बन्धः पुस्तकं पठ्यते तर्हि कथं भवति पुस्तकं पठ्यमानः रामः इति वाक्यं भवति पुस्तकं पठ्यमानः कर्मणि पासिव् वाय्स् अस्ति खलु महोदय पुस्तकं पठ्यमानं खलु पठ्यमानं खलु क्षम्यतां एकनिमेषः न तथा न क्षम्यतां तत्र किञ्चित् मुद्रण अग्रिम स्लैड् तत्र मम दोषः जातः रामेण पुस्तकं पठ्यमानं सत्यं रामेण पठ्यमानं पुस्तकम् इति भवति क्षम्यतां तत्र अग्रिमं दर्शयामि आम् एतत् पश्यतु क्षम्यतां तत्र मम अनवधानेन तत्र किञ्चित् वेगेन कृतम् इति तत्र पश्यतु एतद् इदानीं स्लैड् भवतां पुरतः दृश्यते तत् पश्यतु भवन्तः रामः फलं खादति तत्र किमस्ति तत्र फलं खादन् रामः तस्य कर्मणि प्रयोगः रामेण फलं खाद्यते तर्हि रामेण खाद्यमानं फलम् एवमेव अत्रापि करणीयमस्ति पूर्वतनं तद् मम दोषः जातः रामेण पठ्यमानं पुस्तकं रामेण पठ्यमानं पुस्तकम् इति भवति वाक्यम् एवं तर्हि तत्र किञ्चित् मुद्रणे तत्र दोषः जातः एतत् इदानीम् एवं भवति एवं भवति रामेण
पठ्यमानम् अहम् अत्रैव करेक्षन् करिष्यामि। एवं भवति पठ्यमानं रामेण पठ्यमानं पुस्तकम् इति भवति। अस्तु अहं करिष्यामि अग्रे यदा कस्मैश्चित् प्रेषणात् पूर्वम् अहम् एतत् करेक्षन् कृत्वा प्रेषयिष्यामि क्षम्यताम्। अग्रे तर्हि एतद् अभवत्। इदानीम् एतस्य अग्रिमम् उदाहरणं पश्यामः। लट् लकारे इदानीं माधवः क्षीरं पिबति इति वाक्यम्। माधवः क्षीरं पिबति तस्य कथं भवति? क्षीरं कर्मणि प्रयोगः पीयते माधवेन क्षीरं पीयते। इदानीं प्रथमवाक्यस्य प्रयोगः चतुर्प्रयोगः। क्षीरं पिबन् माधवः माधवेन क्षीरमानं पीयमानं क्षीरं माधवेन पीयमानं क्षीरं क्षीरं किमपि नास्ति। तद् एकवारं प्रोग्रामिङ्ग् करणीयं तावदेव, अन्यत् किमपि नास्ति। मनसि एकवारं तत् प्रोग्राम् भवति पुनः चिन्ता न भवति। तद् आरम्भे किञ्चित् कष्टं भवति, कष्टं नास्ति, एतद् एक्ससैस् अस्ति। एकः प्रश्नः अस्ति, क्षीरं नपुंसकलिङ्गम् अस्ति। नपुंसकलिङ्गं पिबन् एवं नपुंसकलिङ्गं क्षीरं नपुंसकलिङ्गं पिबन् वा पुल्लिङ्गे अस्ति पिबन्तु पिबन् पुल्लिङ्गे अस्ति परन्तु पीयते खलु प्रथम पिबन्तु यतः माधवेन सह एव सम्बन्धः। पिबत् अस्ति किल क्षीरं पिबत् माधवः न कर्तरि प्रयोगः क्रियापदेन सह कर्तृपदस्य सम्बन्धः एव भवति। क्षम्यतां न शङ्का तु भवत्येव, कारण एतत् चत्वारि वाक्यानि एकता भवति, अस्माकं मनसि भवति संशयः, तत्र चिन्ता न करणीया। अग्रे गच्छामः। इदानीम् अग्रे शङ्करः कथां लिखति इति वाक्यम्। शङ्करेण कथा लिख्यते तद् योग्यं। शङ्करेण कथा लिख्यते। इदानीं नेक्स्ट् तत्र कथां लिखन् शङ्करः। योग्यम्। अग्रिमं वाक्यं शङ्करेण लिख्यमाना कथा। सम्यक्। इदानीं पश्यतु, वेगः वर्धितः भवता, वेगः वर्धितः। इदानीम् अग्रिम उदाहरणे इतोपि वेगेन वदन्ति, पश्यतु। सेवकेन कार्यं क्रियते। करेक्ट। अग्रे कार्यं कुर्वन् सेवकः। सम्यक्, रैट्। अग्रे सेवकेन क्रियमाणं कार्यः खलु कार्यः क्रियमाणः। नपुंसकलिङ्गं कार्यं तु नपुंसकलिङ्गे सेवकेन क्रियमाणं कार्यं। रैट्। अर्धाधिकजनाः उक्तवन्तः। योग्यं। सेवकेन क्रियमाणं कार्यम्। अग्रिमं वाक्यम् आरक्षकः चोरं गृह्णाति। आरक्षकेन चोरः गृह्यते। तस्य इदानीं शत्रु चोरं गृह्णन् आरक्षकेन गृह्यमानः चोरः। रैट्। गुड्। उत्तमं सम्यक्।
सम्यक्। अग्रे अहं वार्तां शृणोमि। अहं मया वार्तां शृणोमि। मया वार्ता वार्ता श्रूयते। मया वार्ता श्रूयते। श्रूयते। सम्यक् सम्यक्। शृण्वन् वार्तां शृण्वन् अहं वार्तां शृण्वन् शृण्वन् उत्साहः वर्धितः। रैट्। इतोपि अग्रे अग्रे। मया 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 श्रूयमाना वार्ता। श्रूयमाणा वार्ता। Right. मया शृण्वमाना वार्ता। मया श्रूयमाणा श्रूयमाणा वार्ता। रैट्। नेक्स्ट्। सैट् गीता पृष्ठतः अस्ति महोदय। सत्यम्। भवान् वदतु। किमर्थम् इति न जानामि। आम्। गीता श्लोकं स्मरति। अहं वदामि, चिन्ता न करणीया। गीतया गीतया श्लोकः स्मर्यते। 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 Right. स्मरन् श्लोकं स्मरन्ति। स्मरन्ति स्मरन्ति श्लोकं स्मरन्ति गीता। स्मरन्ति कथं? गीता स्त्रीलिङ्गे अस्ति। स्त्रीलिङ्गमस्ति खलु सीता। स्मर्यमाणः श्लोकं स्मरन्ति गीता गीतया श्लोकः स्मर्यमाणः स्मर्यमाणः श्लोकः गीतया स्मर्यमाणः श्लोकः। पश्यन्तु, पुल्लिङ्गे तत्र गीता तत्र अस्ति स्मरन्ति गीता, तत्र कर्तरिप्रयोगे। कर्मणि प्रयोगे भवति चेत् श्लोकः इति पुल्लिङ्गशब्दः। तेन कारणेन स्मर्यमाणः श्लोकः इति भवति। स्मर्यमाणः श्लोकः इति भवति। रैट्। अग्रिमं वाक्यमस्ति सा ग्रन्थं ददाति। तया ग्रन्थः दीयते। तया ग्रन्थः दीयते। रैट् रैट् गुड्। ददति ग्रन्थं ददति सा। ग्रन्थं ददति सा। तया दीयमानः ग्रन्थः। दीयमानः ग्रन्थः। रैट् रैट् गुड् गुड्। उत्तमम् उत्तमम्। अग्रे। दीयमानः एषः कथां वदति। एतेन कथा वद्यते वद्यते उच्यते उच्यते। नेक्स्ट्। वदन् एषः कथां वदन् एषः एतेन उच्यमाना कथा एतेन। सम्यक् सम्यक् सम्यक्। एतेन उच्यमाना कथा। रैट्। अग्रिमं वाक्यमस्ति महिला शाटिकां क्रीणाति। महिलया शाटिका क्रीयते। शाटिकां क्रीणति महिला। शाटिकां क्रीणति महिला। महिलया क्रियमाणा शाटिका। क्रियमाणः शाटिका। महिलया क्रियमाणा शाटिका। रैट् रैट्। योग्यं योग्यं। नेक्स्ट्। कृषिकः ग्रामं गच्छति। कृषिकेन ग्रामः गम्यते। ग्रामं नपुंसकलिङ्गम् अस्ति। ग्रामः पुल्लिङ्गपदम्। ग्रामः पुल्लिङ्गं। कृषिकेण नगरं ग्रामः गम्यते। नगरं गच्छन् कृषिकः ग्रामं गच्छन् कृषिकः। ग्रामं गच्छन् कृषिकः। कृषिकेण गम्यमानः ग्रामः। कृषिकेण गम्यमानः ग्रामः इति अस्ति। गम्यमानः। छात्रः पाठं पठति।
छात्रेण छात्रेण पाठः पाठः पठ्यते पठ्यते पाठं पठन् पाठः पठन् पठ्यते पाठं छात्रः पठन् पाठं पठन् छात्रः पाठं पठन् छात्रः पाठं पठन् छात्रः पाठं पठन् छात्रः छात्रः छात्रेण छात्रेण पठ्यमानः पठ्यमानः पाठः पाठं पठ्यमानः छात्रः पठ्यमानः आम्। पाठः छात्रेण पाठः पठ्यमानः इतोपि एकमस्ति बालकः चित्रं पश्यति बालकेन बालकेन चित्रं दृश्यते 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 दृश्यन् पश्यन् बालकः पश्यन् पश्यन् चित्रं चित्रं पश्यन् चित्रं पश्यन् बालकः बालकः चित्रं पश्यन् बालकः बालकः Right. बालकेन बालकेन दृश्यमानं चित्रं चित्रम् चित्रं दृश्यमानं चित्रं नपुंसकलिङ्गं खलु दृश्यमानं नपुंसकलिङ्गम् एवम् क्षम्यताम्। इदानीम् अत्र कानिचन वाक्यानि अग्रे दीयते तत्र वाक्ययुगलं दीयते तत्र प्रथमवाक्यं कर्मणि भवति तर्हि प्रथमवाक्यस्य क्रियापदस्थाने शत्रुप्रत्ययः करणीयः तदा प्रयोगः करणीयः प्रयोगं पश्यामः प्रयोगेन वयम् अग्रे कुर्मः यदा पश्यतु वाक्यमस्ति मया विद्यालयः गम्यते विद्यालये ग्रन्थालयः अस्ति इति वाक्यद्वयम् मया विद्यालयः गम्यते विद्यालये ग्रन्थालयः अस्ति इदानीं वाक्यद्वयोः योजनं करणीयं तत्र कथं वाक्यं भवति मया गम्यमाने विद्यालये ग्रन्थालयः अस्ति सप्तमी विभक्ति इति वाक्यं करणीयं ज्ञातम् इदानीं मया विद्यालयः गम्यते विद्यालये ग्रन्थालयः अस्ति तर्हि तद् वाक्यं कथं भवति मया गम्यमाने विद्यालये ग्रन्थालयः अस्ति इति वाक्यं भवति तर्हि वयम् अग्रे पश्यामः एतादृशवाक्यानि करणीयानि अस्माभिः प्रथमवाक्यमस्ति पश्यतु रामेण पाठः पठ्यते तत्र पाठे श्लोकाः सन्ति रामेण पठ्यमाने पाठे श्लोकाः सन्ति रामेण पठ्यमाने पाठे श्लोकाः सन्ति रैट् एवम् अग्रिमं करणीयम् अग्रे आनन्देन कथा लिख्यते कथायां हास्यरसः अस्ति आनन्देन लिख्यमानायां कथायां हास्यरसः अस्ति कथायाम् इति सप्तमी तदाधारेण अस्माभिः किं करणीयम् अत्रापि विभक्तिपरिवर्तनं करणीयं विभक्ति यदा पूर्वं कथमस्ति पाठे इति आसीत् पाठे इत्यत्र सप्तमी तेन कारणेन पठ्यमाने पाठे एष विभक्तिपरिचयार्थम् एषः अभ्यासः अर्थात् कर्मणि शानच् प्रयोगस्य विभक्तिपठनाय विभक्तिपरिशीलनाय अयम् अभ्यासः तर्हि आनन्देन कथा लिख्यते कथायां हास्यरसः अस्ति तत्र कथायाम् इति सप्तमी तेन कारणेन आनन्देन लिख्यमानायां कथायां हास्यरसः अस्ति इति वाक्यं भवति इदानीं पश्यतु गोविन्देन फलं खाद्यते फले बीजानि सन्ति गोविन्देन बीजानि सन्ति अयं बहु सरलः प्रयोगः अत्यन्त सरलः प्रयोगः कारणं तत्र किमपि नास्ति तेतः पूर्वं तु मान एव भवति तत्र भेदः नास्ति केवलं भवताम् अग्रिमवाक्यस्य विभक्ति द्रष्टव्या यदा फले अस्ति चेत् खाद्यमाने
कथायाम् अस्ति चेत् खाद्य लिख्यमानायां, पाठे अस्ति चेत् पठ्यमाने इति। पठ्यमाने। अग्रे वैद्येन वैद्येन पेटिका नीयते। नीयते पेटिकायाम् औषधम् औषधम् अस्ति। अस्ति वैद्येन नीयमानायां पेटिकायाम् औषधमस्ति। औषधमस्ति। औषधम् अस्ति। भवन्तः इदानीं भवतां वेगः राकेट् अभवत् इदानीं। यदा रहस्यं जानीमः आनन्दः भवति, तदा क्लिक् भवति। पश्यतु, भवतः पाठनशैली अस्ति। किमपि नास्ति, भाषायाः वैशिष्ट्यमस्ति, अहं केवलम् उपस्थापयामि। वस्त्राणि गणेशेन वस्त्राणि क्रियन्ते। वस्त्राणि सुन्दराणि सन्ति। सुन्दराणि गणेशेन सुन्दराणि सुन्दराणि सन्ति। भवन्तः कर्तृपदं किमर्थं त्यजति? गणेशेन भवान् श्रीराम भवतः उत्साहः अधिकः जातः, भवान् शब्दान् खादति। क्रियन्ते गणेशेन क्रियमाणानि वस्त्राणि सुन्दराणि। वस्त्राणि सुन्दराणि सुन्दराणि सन्ति। भवता वाक्यानि उच्यन्ते, वाक्यानि अहं शृणोमि। भवता उच्यमानानि वाक्यानि वाक्यानि अहं शृणोमि। वाक्यानि अहं शृणोमि। अग्रिमम् अध्यापकेन पुस्तकानि दीयन्ते। पुस्तकानि भवान् गृहं नयतु। अध्यापकेन दीयमानानि पुस्तकानि भवान् गृहं नयतु। पुस्तकानि भवान् गृहं नयतु। आरक्षकेण चोरः गृह्यते। चोरः पलायनार्थं प्रयतते। आरक्षकेण गृह्यमाणः चोरः पलायनार्थं प्रयतते। अग्रिमं वाक्यमस्ति स्वामिना कर्मकरी। द्रष्टुं शक्नुवन्ति भवन्तः? महोदय पठतु भवन्तः पठतु। स्वामिना कर्मकरी निन्द्यते कर्मकरी अस्वस्था अस्ति। स्वामिना निन्द्यमाना कर्मकरी अस्वस्था अस्ति। अग्रिमम् उदाहरणं तत्र आगतमस्ति। मया कार्यं क्रियते भवान् कार्यस्य विघ्नं मा करोतु। मया क्रियमाणस्य कार्यस्य विघ्नं मा करोतु। भवान् विघ्नं मा करोतु। मया क्रियमाणस्य कार्यस्य भवान् विघ्नं मा करोतु। कार्यस्य इति। अग्रिमं मया वार्ता श्रूयते वार्तायां विशेषः कोऽपि नास्ति। मया श्रूयमाणायां वार्तायां विशेषः कोऽपि नास्ति। रमया श्लोकः स्मर्यते। श्लोकम् अहमपि जानामि। रमया स्मर्यमाणं श्लोकम् अहमपि जानामि। सम्यक् अस्ति। वेरि गुड्, उत्तमम्। अग्रिमं पठ। कृष्णेन गीतं गीयते।
भवति जानाति वा जानाति वा कृष्णेन कृष्णेन गीयमानं गीतं भवति गीतं जानाति भवति जानाति वा एवं गीयमानं गीतम् एवं कृष्णेन गीयमानं गीतं भवती जानाति वा योग्यम् अग्रे शिशुना क्षीरं क्षीरं पीयते गीयते क्षीरं मधुरम् मधुरम् अस्ति अस्ति शिशुना शिशुना पीयमानं पीयमानं क्षीरं क्षीरं मधुरम् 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 अस्ति अस्ति बालिकया उद्यानं दृश्यते उद्याने सुन्दराणि पुष्पाणि सन्ति बालिकया बालिकया दृश्यमाने उद्याने उद्याने सुन्दराणि पुष्पाणि सन्ति सन्ति ओके एवं बालिकया दृश्यमाने उद्याने सुन्दराणि पुष्पाणि सन्ति इदानीम् एवम् एकनिमेषः भवान् तद् रेकार्डिङ्ग् स्टाप् करोतु